दिस इज द पार्ट टू ऑफ गणेश चतुर्थी शुरू ಮಾಡೋಣ. ओम श्री गुरुभ्यो नमः हरि ओम. एकदंताय विद्महे वक्रतुंडाय धीमहि. तन्नो दंती प्रचोदयात्. एकदंतं चतुर्हस्तं पाशमंकुशधारिणं. ऋदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजम्. रक्तं लंबोदरं शूर्पकर्णकं रक्तवाससम्. रक्तगंधानुलिप्तांगं रक्तपुष्पैर्सुपूजितम्. भक्तानुकंपिनं देवं जगत्कारणमच्युतम्. आविर्भूतं च सृष्ट्यादौ प्रकृते पुरुषात् परम्. एवं ध्यायति यो नित्यं स योगी योगिनां वरः. नमो व्रातपतये नमो गणपतये. नमः प्रमतपतये नमस्तेस्तु लंबोदराय. एकदंताय विघ्नविनाशिने शिवसुताय. श्रीवरदमूर्तये नमो नमः. येथदतर्वशीर्षं योधीते. सब्रह्म भूयाय कल्पते. ससर्वविघ्नैर्न बाध्यते. ससर्वत्र सुखमेधते. ससर्वत्र सुखमेधते. सपंच महापापात् प्रमुच्यते. सायमधियानो दिवसकृतं पापं नाशयति. प्रातरधियानो रात्रिकृतं पापं नाशयति. सायं प्रातः प्रयुञ्जानो पापो पापो भवति. सर्वत्र धियानोपविघ्नो भवति. सर्वत्र धियानोपविघ्नो
धर्मार्थ काम मोक्षं च विन्दति। इदमतर्वशीर्षमशिष्याय न देयम्। यो यदि मोहात् दास्यति स पापीयान् भवति। सहस्रावर्तनाद्यम्यं काममधीते तं तमनेन साधयेत्। अनेन गणपतिमभिषिञ्चति स वा आग्मी भवति। चतुर्थ्या मनश्चन जपति स विद्यावान् भवति। इत्यथर्वणवाक्यम् ब्रह्माद्यावरणं विद्या। न बिभेति कदाचनेति यो दूर्वां कुरैर्यजति स वैश्रवणोपमो भवति। यो लार्जैर्यजति स यशोवान् भवति। स मेधावान् भवति। यो मोदकसहस्रेण यजति स वाञ्छितफलमवाप्नोति। यः साज्यसमिद्भिर्यजति स सर्वं लभते। स सर्वं लभते अष्टौ ब्राह्मणान् सम्यक् ग्राहयित्वा। सूर्यवर्चस्वी भवति। सूर्यग्रहे महानद्यां प्रतिमा सन्निधौ वा जप्त्वा। सिद्धमन्त्रो भवति। सिद्धमन्त्रो भवति। महाविघ्नात् प्रमुच्यते। महादोषात् प्रमुच्यते। महापापात् प्रमुच्यते। महाप्रत्यवायात् प्रमुच्यते। स सर्वविद्भवति। स सर्वविद्भवति। य एवं वेदा। इत्युपनिषत्। ॐ भद्रं कर्णेभिः शृणुयाम देवाः। ॐ भद्रं कर्णेभिः शृणुयाम देवाः।
भद्रं पश्ये माक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागंसस्तनूभिः व्यशेम देवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तारक्ष्यो अरिष्ठनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ शान्तिः शान्तिः शान्तिः।